శ్రీగురుభ్యో నమః. శ్రీ సూక్త పూజా విధానంతో లక్ష్మీదేవి పూజ. ధ్యానం. యా సా పద్మాసనస్థా విపులకటితటీ పద్మపత్రాయతాక్షీ గంభీరావర్తనాభిః స్తనభరనమితా శుభ్రవస్త్రోత్తరీయా లక్ష్మీర్దివ్యై గజేంద్రైర్మణిగణఖచితైः స్నాపితా హేమకుంభైః నిత్యం సా పద్మహస్థా మమ వసతు గృహే సర్వమాంగళ్యయుక్తా లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం దాసీభూత సమస్తదేవవనితాం లోకైకదీపాంకురాం శ్రీమన్మందకటాక్షలబ్ధవిభవ బ్రహ్మేంద్రగంగాధరాం త్వాం త్రైలోక్యకుటుంబినీం సరసిజాం వందే ముకుందప్రియాం सहस्रदलपद्मस्य कर्णिकावासिनीं परां शरत्पार्वणकोटीन्दुप्रभाजुष्टकरां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभां शोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवासना ईषद्दास्य प्रसन्नास्यां रम्यां सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां ध्यानेनानेन तां ध्यात्वा चोपचारैः सुसंयुतः ॐ श्रीमहालक्ष्मीदेव्यै नमः. ध्यायामि. आवाहनम्. हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह सहस्रदलपद्मस्थां स्वस्थां च सुमनोहरां शान्तां च श्रीहरेः कान्तां तां भजे जगतां प्रसूम्. ॐ श्रीमहालक्ष्मीदेव्यै नमः. आवाहयामि. आसनम्. ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं विन्देयं गामस्यं पुरुषानहम् अमूल्यरत्नखचितं निर्मितं विश्वकर्मणा आसनं च विचित्रं च महालक्ष्मी प्रतिगृह्यताम्. ॐ श्रीमहालक्ष्म्यै नमः. नवरत्नखचितसुवर्णसिंहासनं समर्पयामि. पाद्यम्. अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी जुषतां पुष्पचन्दनदूर्वादिसंयुतं जाह्नवीजलं शङ्खगर्भस्थितं शुद्धं गृह्यतां पद्मवासिनी. ॐ श्रीमहालक्ष्म्यै नमः. पादयोः पाद्यं समर्पयामि. अर्घ्यम्. कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् शुद्धं गङ्गोदकमिदं सर्ववन्दितमीप्सितं पापेध्मवह्निरूपं च गृह्यतां कमलालये. ॐ श्रीमहालक्ष्म्यै नमः. हस्तयोः अर्घ्यं समर्पयामि. आचमनीयम्. चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीगुंयीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां ऋणे पुण्यतीर्थोदकं चैव विशुद्धं शुद्धिदं सदा गृह्यतां कृष्णकान्ते त्वं रम्यमाचमनीयकम्. ॐ श्रीमहालक्ष्म्यै नमः. मुखे आचमनीयं समर्पयामि. मधुपर्कम्. कापिलं दधिकुन्देन्दुधवलं मधुसंयुतं स्वर्णपात्रस्थितं देवी मधुपर्कं गृहाण भोः. ॐ श्रीमहालक्ष्म्यै नमः. मधुपर्कं समर्पयामि. पञ्चामृतस्नानम्. ॐ श्रीमहालक्ष्म्यै नमः. पञ्चामृतस्नानं समर्पयामि. शुद्धोदकस्नानम्.
आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः पञ्चामृतसमायुक्तम् जाह्नवीसलिलम् शुभम् गृहाण विश्वजननि स्नानार्थम् भक्तवत्सले ॐ श्रीमहालक्ष्मी नमः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रम् उपैतुमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे देहसौन्दर्यबीजं च सदा शोभाविवर्धनम् कार्पासजं च कृमिजं वसनं देवि गृह्यताम् ॐ श्रीमहालक्ष्मी नमः। वस्त्रयुग्मं समर्पयामि। व्यजनचामरम् क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् आभूतिमसमृद्धिं च सर्वान्निर्नुद मे गृहात् शीतवायुप्रदं चैव दाहे च सुखदं परम् कमले गृह्यतां चेदं व्यजनं श्वेतचामरम् ॐ श्रीमहालक्ष्मी नमः। व्यजनचामरैर्वीजयामि। गन्धादिपरिमलद्रव्याणि गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् शुद्धिदं शुद्धिरूपं च सर्वमङ्गलमङ्गलम् गन्धवस्तूद्भवं रम्यम् गन्धं देवि प्रगृह्यताम् ॐ श्रीमहालक्ष्मी नमः। श्रीगन्धं समर्पयामि। मलयाचलसम्भूतं वृक्षसारं मनोहरं सुगन्धियुक्तं सुखदं चन्दनं देवि गृह्यताम् ॐ श्रीमहालक्ष्मी नमः। रक्तचन्दनं समर्पयामि। सिन्धूरं रक्तवर्णं च सिन्धूरतिलकप्रिये भक्त्या दत्तं मया देवी सिन्धूरं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्मी नमः। सिन्धूरं समर्पयामि। कुङ्कुमं कामदं दिव्यं कुङ्कुमं कामरूपिणम् अखण्डकामसौभाग्यं कुङ्कुमं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्मी नमः। कुङ्कुमं समर्पयामि। सुगन्धियुक्तं तैलं च सुगन्धामलकीजलम् देहसौन्दर्यबीजं च गृह्यतां श्रीहरिप्रिये ॐ श्रीमहालक्ष्मी नमः। सुगन्धितैलं समर्पयामि। आभरणं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागं रूपमन्नस्य मयि श्रीश्रयतां यशः रत्नस्वर्णविकारं च देहसौख्यविवर्धनम् शोभादानं श्रीकरं च भूषणं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्मी नमः। आभरणानि समर्पयामि। पुष्पमाला कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् नानाकुसुमनिर्माणं बहुशोभाप्रदं परम् सुरलोकप्रियं शुद्धं माल्यं देवि प्रतिगृह्यताम् ॐ श्रीमहालक्ष्मी नमः। पुष्पमालां समर्पयामि। पुष्पाणि मन्दारपारिजातादीन् पाटलीं केतकीं तथा मरुवामोगरं चैव गृहाणासु नमोऽस्तु ते ॐ श्रीमहालक्ष्मी नमः। पुष्पाणि समर्पयामि। अथ अङ्गपूजा ॐ चपलायै नमः। पादौ पूजयामि। ॐ चञ्चलायै नमः। जानुनी पूजयामि। ॐ कमलायै नमः। कटिं पूजयामि। ॐ कात्यायन्यै नमः। नाभिं पूजयामि। ॐ जगन्मात्रे नमः। जठरं पूजयामि। ॐ विश्ववल्लभायै नमः। वक्षस्थलं पूजयामि।
ॐ कमलवासिन्यै नमः। नेत्रत्रयं पूजयामि। ॐ श्रियै नमः। शिरः पूजयामि। ॐ महालक्ष्मी नमः। सर्वाण्यङ्गानि पूजयामि। अथ श्रीलक्ष्मी अष्टोत्तरशतनामावलिः। ॐ प्रकृत्यै नमः। ॐ विकृत्यै नमः। ॐ विद्यायै नमः। ॐ सर्वभूतहितप्रदायै नमः। ॐ श्रद्धायै नमः। ॐ विभूत्यै नमः। ॐ सुरभ्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाचे नमः। ॐ पद्मालयायै नमः। ॐ पद्मायै नमः। ॐ शुचये नमः। ॐ स्वाहायै नमः। ॐ स्वधायै नमः। ॐ सुधायै नमः। ॐ धन्यायै नमः। ॐ हिरण्मय्यै नमः। ॐ लक्ष्मी नमः। ॐ नित्यपुष्टायै नमः। ॐ विभावर्यै नमः। ॐ अदित्यै नमः। ॐ दित्यै नमः। ॐ दीप्तायै नमः। ॐ वसुधायै नमः। ॐ वसुधारिण्यै नमः। ॐ कमलायै नमः। ॐ कान्तायै नमः। ॐ कामाक्ष्यै नमः। ॐ क्रोधसम्भवायै नमः। ॐ अनुग्रहपरायै नमः। ॐ बुद्धये नमः। ॐ अनघायै नमः। ॐ हरिवल्लभायै नमः। ॐ अशोकायै नमः। ॐ अमृतायै नमः। ॐ दीप्तायै नमः। ॐ लोकशोकविनाशिन्यै नमः। ॐ धर्मनिलयायै नमः। ॐ करुणायै नमः। ॐ लोकमात्रे नमः। ॐ पद्मप्रियायै नमः। ॐ पद्महस्तायै नमः। ॐ पद्माक्षै नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्मोद्भवायै नमः। ॐ पद्ममुख्यै नमः। ॐ पद्मनाभप्रियायै नमः। ॐ रमायै नमः। ॐ पद्ममालाधरायै नमः। ॐ देव्यै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मगन्धिन्यै नमः। ॐ पुण्यगन्धायै नमः। ॐ सुप्रसन्नायै नमः। ॐ प्रसादाभिमुख्यै नमः। ॐ प्रभायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रायै नमः। ॐ चन्द्रसहोदर्यै नमः। ॐ चतुर्भुजायै नमः। ॐ चन्द्ररूपायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दुशीतलायै नमः। ॐ आह्लादजनन्यै नमः। ॐ पुष्ट्यै नमः। ॐ शिवायै नमः। ॐ शिवकर्यै नमः। ॐ सत्यै नमः। ॐ विमलायै नमः। ॐ विश्वजनन्यै नमः। ॐ तुष्ट्यै नमः। ॐ दारिद्र्यनाशिन्यै नमः। ॐ प्रीतिपुष्करिण्यै नमः। ॐ शान्तायै नमः। ॐ शुक्लमाल्याम्बरायै नमः। ॐ श्रियै नमः। ॐ भास्कर्यै नमः। ॐ बिल्वनिलयायै नमः। ॐ वरारोहायै नमः। ॐ यशस्विन्यै नमः। ॐ वसुन्धरायै नमः। ॐ उदाराङ्गायै नमः। ॐ हरिण्यै नमः। ॐ हेममालिन्यै नमः। ॐ धनधान्यकर्यै नमः। ॐ सिद्धये नमः। ॐ स्त्रैणसौम्यायै नमः। ॐ शुभप्रदायै नमः। ॐ रूपवेस्मगतानन्दायै नमः। ॐ वरलक्ष्मी नमः। ॐ वसुप्रदायै नमः। ॐ शुभायै नमः। ॐ हिरण्यप्राकारायै नमः। ॐ समुद्रतनयायै नमः। ॐ जयायै नमः। ॐ मङ्गलादेव्यै नमः। ॐ विष्णुवक्षस्थलस्थितायै नमः। ॐ विष्णुपत्यै नमः। ॐ प्रसन्नाक्षै नमः। ॐ नारायणसमाश्रितायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ सर्वोपद्रववारिण्यै नमः। ॐ नवदुर्गायै नमः। ॐ महाकाल्यै नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ त्रिकालज्ञानसम्पन्नायै नमः। ॐ भुवनेश्वर्यै नमः। इति श्रीमहालक्ष्मी अष्टोत्तरशतनामावलिः।
धूपम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरगुं श्रियं वासय मे कुले वृक्षनिर्यासरूपं च गन्धद्रव्यादिसंयुतम् कृष्णकान्ते पवित्रो वै धूपोऽयं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः धूपं समर्पयामि दीपम् आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गळाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह जगच्चक्षुस्वरूपम् च ध्वान्तप्रध्वंसकारणम् प्रदीपम् शुद्धरूपम् च गृह्यताम् परमेश्वरी ॐ श्रीमहालक्ष्म्यै नमः दीपम् दर्शयामि नैवेद्यम् आर्द्राम् यः करिणीम् यष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह नानोपहाररूपम् च नानारससमन्वितम् नानास्वादुकरम् चैव नैवेद्यम् प्रतिगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः नैवेद्यम् समर्पयामि ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् సత్యంత్వారుతేన పరిషించామి సాయంకాలమైతే ఋతంత్వా సత్యేన పరిషించామి అమృతమస్తు అమృతోపస్తరణమసి స్వాహ ఓం ప్రాణాయ స్వాహ ఓం అపానాయ స్వాహ ఓం వ్యానాయ స్వాహ ఓం ఉదానాయ స్వాహ ఓం సమానాయ స్వాహ మధ్యే మధ్యే పానీయం సమర్పయామి అమృతాపిధానమసి ఉత్తరాపోసనం సమర్పయామి హస్తౌ ప్రక్షాళయామి పాదౌ ప్రక్షాళయామి శుద్ధ ఆచమనీయం సమర్పయామి ఆచమనం శీతలం నిర్మలం తోయం కర్పూరేణ సువాసితం ఆచమ్యతాం మమ జలం ప్రసీదత్వం మహేశ్వరి ఓం శ్రీ మహాలక్ష్మ్यै నమః ఆచమనీయం సమర్పయామి తాంబూలం తాం ఆవహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం ప్రభూతం గావో దాస్యోస్వాన్ విందేయం పురుషానహం తాంబూలం చ వరం రమ్యం కర్పూరాది సువాసితం జిహ్వాజాజ్యచ్ఛేదకరం తాంబూలం దేవి గృహ్యతాం ఓం శ్రీ మహాలక్ష్మ్यै నమః తాంబూలం సమర్పయామి ఫలం నానావిధాని రమ్యాణి పక్వాని చ ఫలాని తు స్వాదురస్యాని కమలే గృహ్యతాం ఫలదాని చ ఓం శ్రీ మహాలక్ష్మ్यै నమః ఫలాని సమర్పయామి దక్షిణ హిరణ్యగర్భగర్భస్థం హేమబీజం విభావసోః అనంతపుణ్యఫలదం అతః శాంతిం ప్రయచ్ఛ మే ఓం శ్రీ మహాలక్ష్మ్यै నమః దక్షిణాం సమర్పయామి నీరాజనం సంరాజం చ విరాజం చాభిస్త్రీర్యాచనో గృహే లక్ష్మీరాష్ట్రస్య యా ముఖే తయా మాసగం సృజామసి చక్షుర్ధం సర్వలోకానాం తిమిరస్య నివారణ ఆర్తిక్యం కల్పితం భక్త్యా గృహాణ పరమేశ్వరి సంతతశ్రీరస్తు సమస్త సన్మంగళాని సంతు నిత్యశ్రీరస్తు నిత్యమంగళాని భవంతు ఓం శ్రీ మహాలక్ష్మ్यै నమః నీరాజనం సమర్పయామి నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి మంత్రపుష్పం ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్నీ చ ధీమహి తన్నో లక్ష్మీః ప్రచోదయాత్ సద్భావపుష్పాణ్యాదాయ సహజ ప్రేమరూపిణే లోకమాత్రే దదామ్యద్య ప్రీత్యా సంగృహ్యతాం సదా ఓం శ్రీ మహాలక్ష్మ్यै నమః మంత్రపుష్పాంజలిం సమర్పయామి ఆత్మప్రదక్షిణ నమస్కారం యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణ పదే పదే
पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां कृपया देवी शरणागतवत्सले अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां परमेश्वरी ॐ श्रीमहालक्ष्मी नमः आत्मप्रदक्षिणनमस्कारान् समर्पयामि ॐ श्रीमहालक्ष्मी नमः छत्रमाच्छादयामि चामरैर्वीचयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि समस्तराजोपचार देवोपचार शक्त्योपचार भक्त्योपचार पूजां समर्पयामि यद्यद्द्रव्यमपूर्वञ्च पृथिव्यामतिदुर्लभम् देवभूषाढ्यभोग्यञ्च तद्द्रव्यं देवि गृह्यताम् सुरासुरेन्द्रादिकिरीटमौक्तिकैर्युक्तम् सदा यत्तव पादकञ्जनम् परावरं पातु वरम् सुमङ्गलं नमामि भक्त्या तव कामसिद्धये भवानि त्वं महालक्ष्मी सर्वकामप्रदायिनी सुपूजिता प्रसन्ना स्यान्महालक्ष्मे नमोऽस्तु ते नमस्ते सर्वदेवानां वरदासि हरिप्रिये या गतिस्त्वस्त्रप्रपन्नां सा मे भूयात् त्वदर्चनात् ॐ श्रीमहालक्ष्मे नमः प्रार्थना नमस्कारान् समर्पयामि नमस्ते सर्वदेवानां वरदासि हरिप्रिये या गतिस्त्वत्प्रपन्नानां सा मे भूयात् त्वदर्चनात् विश्वरूपस्य भार्यासि पद्मे पद्मालये शुभे महालक्ष्मि नमस्तुभ्यं सुखरात्रिं कुरुष्व मे वर्षकाले महाघोरे यन्मया दुष्कृतं कृतं सुखरात्रिः प्रभातेऽद्य तन्मे लक्ष्मीं व्यपोहतु या रात्रिः सर्वभूतानां या च देवेष्वस्थिता संवत्सरप्रियाया च सा मामस्तु सुमङ्गलम् माता त्वं सर्वभूतानां देवानां सृष्टिसम्भवाम् आख्याता भूतले देवी सुखरात्रि नमोऽस्तु ते दामोदरि नमस्तेऽस्तु नमस्त्रैलोक्यमातृके नमस्तेऽस्तु महालक्ष्मि त्राहि मां परमेश्वरी शङ्खचक्रगदाहस्ते शुभ्रवर्णे शुभानने मह्यमिष्टवरं देहि सर्वसिद्धिप्रदायिनी नमस्तेऽस्तु महालक्ष्मि महासौख्यप्रदायिनी सर्वदा देहि मे द्रव्यं धनं धान्यं धरां हर्षं कीर्तिमायुर्यशः श्रियः तुरगान् दन्तिनः पुत्रान् महालक्ष्मि प्रयच्छ मे यन्मया वाञ्छितं देवी तत्सर्वं सफलं कुरु न बाधन्तां कुकर्माणि सङ्कटान्मे निवारय न्यूनं वाप्यतुलं वापि यन्मया मोहितं कृतं सर्वं तदस्तु सम्पूर्णं त्वत्प्रसादान् महेश्वरी क्षमा प्रार्थना यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम् मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु ते अनया श्रीसूक्तविधानपूर्वकध्यान आवाहनादि षोडशोपचार पूजया भगवती सर्वात्मिका श्रीमहालक्ष्मी देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु। कनकधारास्तोत्रम् वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः
प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुदाळिललितोरसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गने वा मातुः समस्तजगताम् महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितस्त्रितकौतुभेयाः हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पथं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाधिनिमन्मथेन मय्यापतेत्तदिह मन्धरमीक्षणार्थम् मन्दालसं चमकरालय कन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि ययादयार्द्रदृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यैः श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गीम् प्रातर्नमामि जगतां जननीमशेषलोकाधिनाथगृहिणीममृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानाम् प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमोभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमाम् गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयाः सुवर्णधारा स्तोत्रम् यत्शङ्कराचार्यनिर्मितम् त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत् सुवर्णधारा स्तोत्रम् यत्शङ्कराचार्यनिर्मितम्
त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत् इति श्रीमत्शङ्करभगवत्कृतौ कनकधारास्तोत्रम् सम्पूर्णम्। सर्वदेवकृतलक्ष्मीस्तोत्रम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाधीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राज्यलक्ष्मी राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तदा रुरुद्दुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवम् पुण्यम् सर्वदेवैः कृतम् शुभम् यः पठेत् प्रातरुत्थाय स वै सर्वम् लभेत् ध्रुवम् अभार्यो लभते भार्याम् विनीताम् सुसुताम् सतीम् सुशीलाम् सुन्दरीम् रम्याम् अतिसुप्रियवादिनीम् पुत्रपौत्रवतीम् शुद्धाम् कुलजाम् कोमलाम् वराम् अपुत्रो लभते पुत्रम् वैष्णवम् चिरञ्जीविनम् परमैश्वर्ययुक्तम् च विद्यावन्तम् यशस्विनम् भ्रष्टराज्यो लभेद्राज्यम् भ्रष्टस्त्रीर्लभते श्रियम् हतबन्धुर्लभेद्बन्धुम् धनभ्रष्टो धनम् लभेत् कीर्तिहीनो लभेत् कीर्तिम् प्रतिष्ठाम् च लभेद्ध्रुवम् सर्वमङ्गलदम् स्तोत्रम् शोकसन्तापनाशनम् हर्षानन्दकरम् सस्वत् धर्ममोक्षसुहृत्पदम् इति सर्वदेवकृतलक्ष्मी स्तोत्रम् सम्पूर्णम्। श्रीलक्ष्मी अष्टोत्तरशतनाम स्तोत्रम्। देव्य उवाच देवदेव महादेव त्रिकालज्ञमहेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतम् लक्ष्मा श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरम् पुण्यम् सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनम् श्रवणाद्भुक्तिमुक्तिदम् राजवस्यकरम् दिव्यम् गुह्याद्गुह्यतरम् परम् दुर्लभम् सर्वदेवानाम् चतुष्षष्टिकलास्पदम् पद्मादीनाम् वरान्तानाम् निधीनाम् नित्यदायकम् समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम् तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तम् शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यासः स इत्यादिप्रकीर्तितः। ध्यानम् वन्दे पद्मकराम् प्रसन्नवदनाम् सौभाग्यदाम् भाग्यदाम् हस्ताभ्यामभयप्रदाम् मणिगणैर्नानाविधैर्भूषिताम् भक्ताभीष्टफलप्रदाम् हरिहरब्रह्मादिभिः सेविताम् पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्ताम् सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवळतराम् शुकगन्धमाल्यशोभे
भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां सुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम् पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां रूपवेस्म्यगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये त्रिकालं यो जपेद्विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत्येत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भृगुवारे शतं धीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भुक्त्वा तु विपुलान् भोगानन्ते सायुज्यमाप्नुयात् सायङ्काले पठेन्नित्यं सर्वदुःखोपशान्तये पठंस्तु चिन्तयेद्देवीं सर्वाभरणभूषिताम् इति श्रीमहालक्ष्मी अष्टोत्तरशतनामस्तोत्रपारायणं सम्पूर्णम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवि नारायण नमोऽस्तुते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महीं महीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु। ॐ शान्तिः शान्तिः शान्तिः। वासुदेव।